श्रीगुरुभ्यो नमः। शतरुद्रीयम् ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचाभासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षमाला सुललितवपुषस्याम्भवामूर्तिभेदाः रुद्राः स्त्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराज्यम् ब्रह्मणाम् ब्रह्मणस्वत आनुशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। व्यास उवाच प्रजापतीनाम् प्रथमम् तेजसाम् पुरुषम् प्रभुम् भुवनम् भूर्भुवम् देवम् सर्वलोकेश्वरम् प्रभुम् ईशानाम् वरदम् पार्थ दृष्टवानासि शङ्करम् तम् गच्छ शरणम् देवम् वरदम् भुवनेश्वरम् महादेवम् महात्मानम् ईशानम् जटिलम् शिवम् त्रक्षम् महाभुजम् रुद्रम् शिखिनम् चीरवासनम् महादेवम् हरम् स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्राधानमधिकम् जगत्प्रीतमधीश्वरम् जगद्योनिम् जगद्दीपम् जयतम् जगतो गतिम् विश्वात्मानम् विश्वसृजम् विश्वमूर्तिम् यशस्विनम् विश्वेश्वरम् विश्ववरम् कर्माणामीश्वरम् प्रभुम् शम्भुम् स्वयम्भुम् भूतेशम् भूतभव्यभवोद्भवम् योगम् योगेश्वरम् सर्वम् सर्वलोकेश्वरेश्वरम् सर्वश्रेष्ठम् जगत्श्रेष्ठम् वरिष्ठम् परमेष्ठिनम् लोकत्रयविधातारमेकम् लोकत्रयाश्रयम् सुदुर्जयम् जगन्नाथम् जन्म मृत्युजरागतिम् ज्ञानात्मानाम् ज्ञानगम्यम् ज्ञानश्रेष्ठम् सुदर्विदम् दातारम् चैव भक्तानाम् प्रसादविहितान् वरान् तस्य पारिषदा दिव्या रूपैर्नानाविधैर्विभोः वामना जटिला मुण्डा ह्रस्वग्रीवमहोदराः महाकाया महोत्साहो महाकर्णास्तथा परे आननैर्विकृतैः पादैः पार्थवेषैश्च वैकृतैः ईदृशैश्च महादेवः पूज्यमानो महेश्वरः सशिवस्तात तेजस्वी प्रसादाद्यादिते घृतः तस्मिन् घोरे सदा पार्थ सङ्ग्रामे रोमहर्षिणे द्रौणिकर्णकृपैर्गुप्ताम् महेश्वासैः प्रहारिभिः कस्ताम् सेनाम् तदा पार्थ मनसापि प्रदर्शयेत् ऋते देवान् महेश्वासात् बहुरूपान् महेश्वरात् तातुमुत्सहते तस्मिन्नग्रतः स्थिते न हि भूतम् समन्तेन त्रिषु लोकेषु विद्यते गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसङ्ना हतभूयिष्ठा वेपन्ति च पतन्ति च तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि ये चान्ये मानवा लोके ये च स्वर्गजितो नराः ये भक्ता वरदम् देवम् शिवम् रुद्रमुमापतिम् इह लोके सुखम् प्राप्यते यान्ति परमाम् गतिम् नमस्कुरुष्व कौन्तेय तस्मै शान्ताय वै सदा रुद्राय सितिकण्ठाय कनिष्ठाय सुवर्चसे कपर्दिने कराळाय हर्यक्षवरदाय च याम्याय रक्तकेशाय सद्वृत्ते शङ्कराय च
काम्याय हरिनेत्राय स्थाणुवे पुरुषाय च हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे भास्कराय सुतीर्थाय देवदेवाय रंहसे बहुरूपाय प्रियाय प्रियवाससे उष्णीषिणे सुवक्त्राय सहस्राक्षाय मेडुषे गिरीशाय सुशान्ताय पतये क्षीरवाससे हिरण्यबाहवे राजन्नुग्राय पतये दिशाम् पर्जन्यपतये चैव भूतानाम् पतये नमः वृक्षाणाम् पतये चैव गवाञ्च पतये तथा वृक्षैरावृतकायाय सेनान्ये मध्यमाय च स्रुवहस्ताय देवाय धन्विने भार्गवाय च बहुरूपाय विश्वस्य पतये मुञ्जवाससे सहस्रशिरसे चैव सहस्रनयनाय च सहस्रबाहवे चैव सहस्रचरणाय च शरणम् गच्छ कौन्तेय वरदम् भुवनेश्वरम् उमापतिः विरूपाक्षम् दक्षयज्ञनिबर्हणम् प्रजानाम् पतिमव्यग्रम् भूतानाम् पतिमव्ययम् कपर्दिनम् वृषावर्तम् वृषनाभम् वृषध्वजम् वृषदर्पम् वृषपतिम् वृषशृङ्गम् वृषर्षभम् वृषाङ्कम् वृषभोदारम् वृषभम् वृषभेक्षणम् वृषायुधम् वृषशरम् वृषभूतम् महेश्वरम् महोदरम् महाकायम् दीपिचर्मनिवासिनम् लोकेशम् वरदम् मुण्डम् ब्रह्मण्यम् ब्राह्मणप्रियम् त्रिशूलपाणिम् वरदम् खड्गचर्मधरम् शुभम् पिनाकिनम् खड्गधरम् लोकानाम् पतिमीश्वरम् प्रपद्ये शरणम् देवम् शरण्यम् क्षीरवासनम् नमस्तस्मै सुरेशाय यस्य वैश्रवणः सखा सुवाससे नमो नित्यम् सुव्रताय सुधन्विने धनुर्धराय देवाय प्रियधन्वाय धन्विने धन्वन्तराय धनुषे धन्वाचार्याय ते नमः उग्रायुधाय देवाय नमः सुरवराय च नमोऽस्तु बहुरूपाय नमस्ते बहुधन्विने नमोऽस्तु स्थाणवे नित्यम् नमस्तस्मै सुधन्विने नमोऽस्तु त्रिपुरघ्नाय भवघ्नाय च वै नमः वनस्पतीनाम् पतये नराणाम् पतये नमः मातॄणाम् पतये चैव गणानाम् पतये नमः गवाञ्च पतये नित्यम् यज्ञानाम् पतये नमः अपाञ्च पतये नित्यम् देवानाम् पतये नमः पूष्णोदन्तविनाशाय त्रक्षाय वरदाय च हराय नीलकण्ठाय स्वर्णकेशाय वै नमः। శ్రీ శివాష్టోత్తర శతనామావళి. ఓం శివాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం పినాకినే నమః. ఓం శశిశేఖరాయ నమః. ఓం వామదేవాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం కపర్దినే నమః. ఓం నీలలోహితాయ నమః. ఓం శంకరాయ నమః. ఓం శూలపాణినే నమః. ఓం ఖట్వాంగినే నమః. ఓం విష్ణువల్లభాయ నమః. ఓం సిపివిష్టాయ నమః. ఓం అంబికానాథాయ నమః. ఓం శ్రీకంఠాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం భవాయ నమః. ఓం శర్వాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం సితికంఠాయ నమః. ఓం శివాప్రియాయ నమః. ఓం ఉగ్రాయ నమః. ఓం కపాలినే నమః. ఓం కామారయే నమః. ఓం అంధకాసురసూదనాయ నమః. ఓం గంగాధరాయ నమః. ఓం లలాటాక్షాయ నమః. ఓం కాలకాలాయ నమః. ఓం కృపానిధయే నమః. ఓం భీమాయ నమః. ఓం పరశుహస్తాయ నమః. ఓం మృగపాణయే నమః. ఓం జటాధరాయ నమః.
ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सर्वमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवासने नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमदाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ अहिर्बुद्ध्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरसवे नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पूषदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। इति श्रीशिवाष्टोत्तरशतनामावलिः। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारमुख्यबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षाध्वरनासकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवाच्युतशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय ॐ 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 नमः शिवाय पञ्चाक्षरमिदं पुण्यम् यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।